स्वागतमत्र भवतां सर्वेषां कार्यक्रमे अस्मिन् संस्कृत सौरभम् इति आकाशवाण्याः दिल्ली केन्द्रस्य राजधानी वाहिकातः प्रतिपक्षं प्रसार्यमाणे अर्धहोरावधिके श्रव्य संस्कृत पत्रिका कार्यक्रमे भवतां सर्वेषां हार्दिकं स्वागतम्। भवन्तः जानन्ति यत् गणतन्त्र दिवसः आसन्न निकटः एव वर्तते, अतएव अस्माभिः कार्यक्रमे अस्मिन् एकः गणतन्त्र दिवस विषयकः आलेखः अपि च संस्कृत विदुषः साक्षात् सम्भाषणं प्रस्तूयते। सौभाग्येन अस्माकं मध्ये अद्य स्वामी रामतीर्थ संस्कृत अकादम्याः परामर्शदाता अपि च कार्यक्रम संयोजकः श्री सत्यवान शास्त्री महोदयः विराजते। भगवन् भवतां स्वागतं व्याहरामः। धन्यवादः महोदय। मत्पक्षतः आकाशवाण्याः पक्षतः अपि च आकाशवाण्याः श्रोतॄणां पक्षतः भवतां हार्दिकं स्वागतम्। धन्यवादः। अस्माकं श्रोतॄणां कृते भवन्तः कृपया ज्ञापयन्तु यत् स्वामी रामतीर्थ संस्कृत अकादमी कानि कानि कार्याणि करोति, अपि च तेषां कार्यार्थं कीदृश्यः योजनाः प्रकल्पयति इति। अवश्यम्। आरम्भे अहं वदामि, स्वामी रामतीर्थ संस्कृत अकादम्याः स्थापना 16अधिक-द्विसहस्रतमे वर्षे अप्रैल मासे वयं 5 संस्कृतप्रेमीजनाः मिलित्वा अस्य स्थापनां कृतवन्तः। एवम् अस्माकं मनसि एकं चिन्तनम् आगतं, वयं बाल्यकालात् संस्कृतं पठन्तः स्म, संस्कृतं केवलं संस्कृतजनानां कृते एव अस्ति अथवा संस्कृत इतरजनाः अपि संस्कृतं पठितुं शक्नुवन्ति, अथवा ये संस्कृतविषये किञ्चिदपि न जानन्ति, किं ते संस्कृतम् इतोपि इत्युक्ते ज्ञातुं शक्नुवन्ति। तथा अस्माभिः सर्वैः वयं सर्वे 5 जनाः मिलित्वा चिन्तितवन्तः, किमर्थं न संस्कृताय इतोपि अस्माभिः कार्यं करणीयम्। तदनन्तरं वयं 5 मित्राणि मिलित्वा स्वामी रामतीर्थ फाउण्डेशन् इति एकं तत्र निर्मितवन्तः। मम जिज्ञासा एषा वैयक्तिकी जिज्ञासा, यतो हि मया अध्ययनं कृतं काश्याम्। तस्मिन् काले छात्रावस्थायां स्वामी रामतीर्थ महोदयानाम् अनेकानि पुस्तकानि पठितानि। सत्यं। तेषां जीवनम् अद्भुतम्। राष्ट्रस्य कृते तैः सुमहद् योगदानं कृतं। समीचीनं। तर्हि स्वामी रामतीर्थ इति नाम्नः चयनं किमर्थं कृतम् इति मम जिज्ञासा अस्ति। स्वामी रामतीर्थ महोदयानां वस्तुतः स्वामी रामतीर्थ महापुरुषाः सन्ति। समाजे अहं बहु अल्परूपेण एव जानामि तेषां विषये। एकवारम् अक्षमात् मम मित्रमस्ति डॉक्टर अनुराग कुमार मिश्र, एवं सः मां स्वीकृत्य एकवारं स्वामी रामतीर्थ मिशन् अस्ति, सः तत्र मां स्वीकृत्य गतवान्। एवं तत्र आवां द्वौ यदा पुस्तकालयं गतवन्तः, तत्र एकः पुस्तकालयः अस्ति, पुस्तकालये बहुविधपुस्तकानि सन्ति। अनुरागजी उक्तवान्, पश्यतु, समाजे वयं बहुविधमहापुरुषाणाम् अध्ययनं कुर्मः, पश्यामः, तेषां वचांसि शृणुमः, किन्तु अद्य वर्तमानसमये कुत्रापि स्वामी रामतीर्थ महोदयानाम् एतेषां महापुरुषाणां कुत्रापि श्रवणं, कुत्रापि दर्शनं नास्ति। भवान् एकं लघुपुस्तकं स्वीकरोतु, तेषां जीवनी तत्र लिखिता आसीत्, तेषां जीवनीम् एकवारं पश्यतु, अनन्तरं भवान् चिन्तनं करोतु, अस्माकं भारतदेशस्य यः समाजः अस्ति, तस्मिन् समाजे स्वामी रामतीर्थः कीदृशं कार्यं सम्पादितवान्, अस्माकं कृते तत्र किं किम् उपयोगी कार्यं सः कृतवान्। अहं 15 निमेषपर्यन्तम् एकं लघुपुस्तकमासीत् जीवनवृत्तमिति, तद् पठितवान्। तद् पुस्तकं पठित्वा अहं ज्ञातवान्, किमर्थं न स्वामी रामतीर्थ महोदयानां नाम स्वीकृत्य वयं सर्वे मिलित्वा एकं नूतनं प्रकल्पम् अत्र योजयामः। पुनः मम मित्रं उक्तवान्, अत्र पुनः राम शब्दः अस्ति, तीर्थ शब्दः अस्ति, अतः सर्वे यदा एतस्य उपरि यदा चिन्तनं कुर्वन्तः आसन्, उक्तवन्तः सर्वे ओम् इति, वयं स्वामी रामतीर्थ नाम्नः अकादम्याः नाम स्थापयामः। अपि च सत्यवान् महोदय, स्वामी रामतीर्थ महाभागा गणितस्य आचार्याः, प्रोफेसर् आसन्। सत्यं, गणितस्य आचार्य। उर्दू भाषायां, फारसी भाषायां तैः अनेकानि पद्यानि विरचितानि। तेषां सुप्रसिद्धं पद्यं मुरारी बापू रामकथा गायकः गायति, जंगल में जोगी रहता है, कभी हंसता है, कभी रोता है। अपि च
चाह मिटी चिंता मिटी मनवा बेपरवा इति रामतीर्थ महाभागानाम् एतत् सर्वं सत्यं, वर्तते। हाँ, ते तु साक्षात् तत्त्वदर्शिनः। तत्त्वदर्शी संस्कृतं न जानन्ति स्म, तत्र परं संस्कृतस्य अध्ययनं अध्ययनं कृतवान् अस्ति। उपनिषदाम् अध्ययनं तत्र ऋषिकेशे वर्तते, कैलासाश्रमे तत्र कृतम् इति ऐतिहासिकं प्रमाणं वर्तते। सत्यं अतएव सुष्ठु नाम इति अस्माभिः समर्थ्यते, अपि च हृदयेन स्वीक्रियते। साधु, धन्यवादः। एवं तत्र संस्कृत अकादम्याः निर्माणं वयं किमर्थं कृतवन्तः? वस्तुतः किम् अस्ति, अहं संस्कृत छात्रो अस्मि, साम्प्रतं संस्कृतं पाठयामि, किन्तु अस्माभिः एवम् अनुभूतं संस्कृताय यावत् कार्यम् अस्माभिः करणीयं, यावत् कर्तव्यम् आसीत्, तावत् वर्तमानसमये तादृशं कार्यं न वर्तते। संस्कृतभाषा अथवा तस्य साहित्यं यावदस्ति, संस्कृतसाहित्यं यदस्ति, किं तद् सौकर्यमस्ति? वर्तमानसमये वयं पश्यामः, षष्ठीकक्षातः द्वादशकक्षापर्यन्तं यः पाठ्यक्रमः अस्ति, मम तु अनुभवः अस्ति, अहं तेन अनुभवेन अहं वदामि, तत्र सर्वेषामपि एकमेव लक्ष्यं भवति, शीघ्रं वयं पाठ्यक्रमं समापयामः, अस्माकं कार्यं समाप्तम्। अस्माकं चिन्तनं तत्र किम् अस्ति, संस्कृत अकादम्याः, स्वामी रामतीर्थ संस्कृत अकादम्याः, वयं संस्कृतक्षेत्रं विहाय किञ्चित् बहिः गच्छामः। एवं अन्येषु क्षेत्रेषु यथा वयं समाजं गच्छामः, समाजे ये जनाः सन्ति तैः सह मेलनं कुर्मः, तैः सह मेलनं कृत्वा वयं वदामः संस्कृतं पठन्तु, संस्कृतं प्रति आगच्छन्तु, संस्कृतं पठित्वा भवन्तः तत् कार्यं कर्तुं शक्नुवन्ति। एवं सर्वे अपि जानन्ति। अस्माकम् आरम्भिककार्यं यदस्ति, वयं षष्ठीकक्षातः द्वादशकक्षापर्यन्तं ये छात्राः पठन्ति, तेषां कृते अस्माकम् आरम्भे एकः कार्यक्रमः अस्ति। वयं लघु लघु छात्रान् स्वीकृत्य पठामः, तान् सर्वान् वयं वदामः, पाठयामः। अस्माकम् एकः समूहः अस्ति, केवलं देहल्यामेव न, वयं देहलीतः बहिः अपि गच्छामः। देहलीतः बहिः गत्वा वयं छात्रान् प्रति वयं तेषां सर्वेषां याः समस्याः सन्ति तान् सर्वान् वयं पृच्छामः, संस्कृतं यदा भवान् पठति भवतः पुरतः का समस्या आगच्छति, संस्कृतस्य यदा भवान् अध्ययनं करोति भवान् रुचिकरेण पठति अथवा बलात् पठति। वस्तुतः सर्वत्र तादृशी व्यवस्था नास्ति। तदा तेषाम् अनुभवेन वयं स्वस्य अनुभवं योजयित्वा तदा वयं वदामः, संस्कृतं पठित्वा भवान् तत् कार्यं कर्तुं शक्नोति। यत् ये संस्कृत भाषां नैव जानन्ति आङ्ग्लभाषां जानन्ति कुर्वन्ति, तद्वत् संस्कृत भाषामपि। वस्तुतः किम् अस्ति महोदय, समस्या एका नास्ति, बहुविध समस्याः सन्ति। यथा आङ्ग्लभाषी जनाः कार्यं कृतवन्तः स्वभाषायाः उत्थानं कर्तुं, तथा संस्कृत जगति न अभवत्। संस्कृत जगति अपि यथा आङ्ग्लजनाः कार्यं कृतवन्तः, तेषां कार्यं किम् आसीत्, ते लघु लघु समूहं गतवन्तः। साम्प्रतमपि तेषां तादृशमेव कार्यक्रमः चलति, किन्तु संस्कृत जगति तथा नास्ति। संस्कृतस्य ये विद्वांसः सन्ति तेषामपि अहम् अनुभूतवान्। अहं बाल्यकालात् गुरुकुले अहं वासं कृतवान्। अहं स्वयं हिन्दी माध्यमेन संस्कृतस्य अध्ययनं कृतवान्। 5 वर्षाणि यावत् अहं हिन्दी माध्यमेन संस्कृतस्य यदा अध्ययनं कृतवान्, मम मुखे एकः शब्दः अपि संस्कृतस्य न आसीत्। तर्हि अत्र वक्तुं शक्यते सत्यवान् महोदय, यत् संस्कृत पाठनं, संस्कृतस्य अध्यापनं संस्कृतमाध्यमेन विश्वविद्यालयेषु महाविद्यालयेषु संस्कृतं पाठयन्ति, आङ्ग्लभाषा माध्यमेन हिन्दी भाषा माध्यमेन वा कर्तुम् इच्छन्ति। साम्प्रतं यथा स्नातक स्नातकोत्तर परीक्षा इत्यादिकं वर्तते, तद्वत् किमपि आयोज्यते अनेन अकादम्या? तद्वत् अपि संस्कृत अस्माकं स्वामी रामतीर्थ संस्कृत अकादमी द्वारा बहुविध कार्यक्रमाः सन्ति। एकं तु स्वामी रामतीर्थ संस्कृत अकादमी द्वारा अन्तर्जाल निर्मितः अस्ति। एवं वेबसाइट् इति निर्मितम् अस्ति। वेबसाइट् उपरि बहुविध कार्यक्रमाः सन्ति, तत्र वयं द्रष्टुं शक्नुमः। पुनश्च ऑनलाइन माध्यमेन अपि इदानीम् अस्माकं पाठ्यक्रमः आरब्धः। इदानीं साम्प्रतं वर्तमानसमये केवल भारतदेशे एव न, वस्तुतः विदेशेषु अपि ये छात्राः पठन्ति, संस्कृतस्य अध्ययनं कुर्वन्ति, ते छात्राः अपि ऑनलाइन माध्यमेन योजिताः। तेषां या समस्याः भवन्ति, वयं तासां सर्वासां समस्यानां ऑनलाइन माध्यमेन तासां समस्यानां समाधानं कुर्मः। वर्तमानसमये 12 राज्येषु
ये भारतीय प्रशासनिक सेवाया अध्ययनं IAS, IAS IPS इत्यादिकम् अध्ययनं कुर्वन्ति ते अपि इदानीम् अस्माकं सम्पर्के सन्ति। सप्ताहे द्विवारं त्रिवारं तेषां लेखः इत्युक्ते आगच्छति, ते तत्र समस्याः इत्यादि लिखित्वा प्रेषयन्ति। वयं तासां सर्वासां समस्यानां वस्तुतः वयं साक्षात् न कुर्मः, अस्माकं भारतदेशे बहुविध विद्वांसः सन्ति, वयं तां समस्यां लिखित्वा यः विद्वान् पुरुषः अस्ति अस्माकं निष्णातः विषयस्य विशेषज्ञः, चिन्तयतु साहित्यस्य कापि समस्या अस्ति, अस्माकं भारतदेशे सर्वत्रापि विद्वांसः संस्कृतस्य, किन्तु सः इत्युक्ते तं कोऽपि न जानाति एव। सः यदा सेवानिवृत्तिं प्राप्य तत्र गृहे वासं करोति, अनन्तरं तं कश्चिदपि न पृच्छति। वयं तेषां सर्वेषामपि सूचीनिर्माणं कृतवन्तः, कः कः कुत्र कुत्र संस्कृताय कार्यं कृतवान्, तस्य कार्यक्षेत्रं कुत्र अस्ति। अन्तर्जालमाध्यमेन वयं तस्य सम्पर्कम् अन्विष्टवन्तः। तदनन्तरं वयं तत्र दूरवाणीं कृतवन्तः, महोदयः भवतां कृते एकं निवेदनमस्ति, वयम् एतादृशं कार्यम् आरब्धवन्तः संस्कृतसेवाय, किं भवतां समीपे अस्माकं कृते समयः अस्ति, वयं संस्कृताय एतादृशं कार्यं कर्तुम् इच्छामः। सः बहु उत्साहेन अङ्गीकरोति। एवं, तत्तु साधु, तेषां सेवितुं शक्नुवन्ति। सत्यम्। अनन्तरं सः वदति, भारतीय प्रशासनिक सेवा निमित्तम् अद्य छात्राः संस्कृतं स्वीकृत्य अध्ययनं कुर्वन्ति, एतत् बहु वरम्। यदि एतादृशमपि यदि कार्यं यदि संस्कृतभाषां स्वीकृत्य कर्तुं शक्यते तत्तु बहु प्रशंसनीयमस्ति। वस्तुतः तेषां वचांसि श्रुत्वा अस्माकमपि उत्साहः आगच्छति। तदनन्तरं तस्य यः समस्यां प्रेषयति तस्याः समस्यायाः निवारणं कृत्वा वयं तत्र साक्षात् प्रेषयामः। पुनः इदानीं बहुविधसङ्ख्या अस्माकं वर्धिता, तां संख्यां स्वीकृत्य वयम् इदानीं शनैः शनैः अस्माकं प्रचारप्रसारः चलति। एवमेव। तर्हि एका अपरा जिज्ञासा अस्ति यत् संस्कृत अध्ययने अनेकाः समस्याः यथा अत्र भवता वर्णितं तद्वद् वर्तते, तर्हि प्रामुख्येन का समस्या? अहं जानामि शास्त्रीया भाषा, पारंपरिकी भाषा, अपि च विदुषां भाषा इत्यादिकं सर्वे, अपि च मृता भाषा इति आक्षेप्यते। सत्यं। परं यदि वयं प्रशासनं तु करोति एव, केन्द्र प्रशासनं कार्यं करोति, प्रशासनस्य संचार माध्यमानि एतदर्थं कार्यं कुर्वन्ति, विश्वविद्यालयाः विद्यालयाः अपि पाठयन्ति, परं यथा कार्यं क्रियते स्वैच्छिकरूपेण तत्र का प्रमुखा समस्या अस्ति या एतत् कार्यम् अवरोधयति? पश्यतु महोदय, अत्र यदि वयं वास्तविकरूपेण पश्यामः, समाजं यदा वयं गच्छामः अस्माकं सर्वेषामपि मनसि एकं चिन्तनम् आगच्छति, संस्कृतं प्रति समाज विमुखो अस्ति। वस्तुतः स्थितिः किम् अस्ति? स्थितिः अस्ति समाज विमुखः नास्ति। ये संस्कृतं जानन्ति, ये संस्कृतं पठन्ति, ये संस्कृतं पाठयन्ति, ते सर्वे विमुखाः सन्ति। इदानीं वयं चिन्तयतु, अहम् एकम् उद्योगं प्राप्तवान्, संस्कृतं पठित्वा संस्कृतस्य अध्ययनं कृत्वा उद्योगं प्राप्तवान्। तदनन्तरं मम कार्यं किं? मम कार्यं केवलम् एतदेव अस्ति, अहं विद्यालयं गत्वा केवलं छात्रेभ्यः संस्कृतं पाठित्वा गृहम् आगच्छेयम्? नैव। मम इतोपि एकं कर्तव्यं वर्तते। अहं यदि मम समीपे समयः वर्तते, अहं विद्यालयतः आगत्य ये संस्कृतं पठितुम् इच्छन्ति, बहुविध जनाः सन्ति येषां समीपे आर्थिकस्थितिः बहु इत्युक्ते विकटा अस्ति, तेषां कृते अपि समयः दातुं शक्यते। अन्ये अपि यथा देहल्यां नवगुरुकुलानि सन्ति, एवं नवगुरुकुलेषु कीदृशम् अध्ययनं भवति अथवा कुत्र कुत्र तेषाम् अध्ययनं चलति, केन माध्यमेन चलति, कश्चिदपि न जानाति। यदि अहम् एकम् उदाहरणरूपेण वदामि, यदि वयम् एकं गुरुकुलं गत्वा तत्र यदि वयं चर्चां कुर्मः, भवतां ये छात्राः सन्ति ते केन माध्यमेन कथं पठन्ति, तत्र वयं तेषां छात्राणामपि साहाय्यं कर्तुं शक्नुमः। अस्माकम् अकादमी अनेन प्रकारेण कार्यं करोति। किं भवान् अस्माकं साहाय्यं स्वीकर्तुं शक्नोति? न इति कश्चिदपि न वदिष्यति। अस्माकं स्वामी रामतीर्थ संस्कृत अकादमी द्वारा एतदेव चिन्तनं कृतमस्ति यत् वयं भिन्न भिन्न स्थानेषु गच्छामः, यत्र आवश्यकता वर्तते वयम् आवश्यकता अनुसारेण तस्य आवश्यकतायाः पूर्तिं वयं कुर्मः। तर्हि सत्यवान् महोदय, किम् एवमपि अनुभूयते यत् एतेषु पारम्परिकेषु विद्यालयेषु अपि किञ्चित् परिवर्तनं स्यात्? परिवर्तनमिति आधुनिकता या वर्तते
येन युवजनाः आकृष्टाः भवेयुः तदर्थं किमपि परिवर्तनं कर्तुं पार्यते। सत्यं, तत्र परिवर्तनं बहु आवश्यकमस्ति। वस्तुतः गुरुकुलानां या स्थितिः अस्ति कूपमण्डूकः इव वर्तते। स्पष्टमस्ति, सामान्य धारणा अस्ति। सर्वेषां जनानां मनसि एकमेव चिन्तनम् आगच्छति, गुरुकुलं नाम यत्र कटिवस्त्रं धरति, कारांशुकं धरति, शिखां धरति, तिलकं धरति, पारंपरिक परिवेशः, पारंपरिकः पंडिताः। किन्तु अहम् अयं विषयम् अङ्गी न करोमि। वस्तुतः अस्माभिः ततः किञ्चित् बहिः आगन्तव्यम्। वर्तमान समये यदि वयम् एवं चिन्तयामः, वयं युतकं धृत्वा उरुकं धृत्वा अपि संस्कृतस्य अध्ययनं कर्तुं शक्नुमः। केवलं पारंपरिक परिवेशं धृत्वा एव संस्कृतं पठितुं शक्नुवन्ति अथवा तस्य अध्ययनं कर्तुं शक्नुवन्ति नैव। यः आङ्ग्लभाषां पठति सः अपि संस्कृतस्य अध्ययनं कर्तुं शक्नोति। यः क्षेत्रीयभाषां पठति सोऽपि संस्कृतस्य अध्ययनं कर्तुं शक्नोति। पुनश्च तत्र इतोपि एकः विषयः अस्ति, यः संस्कृतं विहाय इतर कार्यं करोति, चिन्तयतु अभियन्ता अस्ति, चिकित्सकः अस्ति, अधिवक्ता अस्ति, अथवा कश्चित् अनुवादकः अस्ति, भिन्नं यद् किमपि कार्यं करोति, कृषकः अस्ति। अहम् एकं वदामि, मेरठ जनपदे एकः कृषकः अस्ति। अहं 20 वर्षेभ्यः तस्य परिचयं जानामि। सः निरक्षरः, सः एकमपि शब्दं लेखितुं न जानाति, किन्तु सः संस्कृतेन सम्भाषणं करोति। वर्तमान समये यथा संस्कृत भारती द्वारा निर्धारितमस्ति, सम्पूर्ण भारते 5 ग्रामाः तादृशाः सन्ति यत्र अहर्निशं संस्कृत सम्भाष्यते। संस्कृत माध्यमेन तत्र इत्युक्ते वार्तालापः भवति। मम एतदेव कथनमस्ति, केवलं गुरुकुले एव संस्कृतम् इत्युक्ते तस्य यद् रूपम् अस्ति, गुरुकुलात् बहिः अपि व्यावहारिक जीवने अपि संस्कृतस्य आनयनम् आवश्यकमस्ति। वयम् इदानीं चिन्तयतु, वयं प्रातःकालतः रात्रिकालपर्यन्तं यत् व्यवहारं सम्पादयामः, यथा हिंदी भाषया वयं प्रतिदिनं यद् व्यवहारं कुर्मः, तद् व्यवहारं वयं संस्कृत भाषायां यदि आरम्भं कुर्मः सरलमाध्यमेन, वस्तुतः आरम्भः यदा वयं कुर्मः किञ्चित् काठिन्यं तु अनुभूयते। कस्यापि भाषा यद् अध्ययनं भवति किञ्चित् काठिन्यम् अनुभूयते, किन्तु यदि आरम्भः यदि करोति, तस्य यदि आरम्भः क्रियते, शनैः शनैः सः संस्कृतं प्रविशति, अनन्तरं तस्य उद्धारः निश्चयेन भवति। अच्छा, एतदर्थं यद् अस्माभिः अनुभूयते, अस्माभिः इति संस्कृतजनैः ये संस्कृतक्षेत्रे कार्यं कुर्वन्ति, यत् संस्कृतस्य अध्ययनेन व्यावहारिकलाभाः अपि च अपरेपि लाभाः, अपरेपि इति व्यक्तिविकासस्य कृते चतुर्दिक् समग्र व्यक्तित्व विकासार्थं संस्कृतभाषायाः प्रभावः, संस्कृतभाषायाः अध्ययनं किं किं करोति, कान् लाभान् प्रापयति इत्यादिकं, किम् एतदपि कार्यं करणीयमस्ति वा? स्वामी रामतीर्थ संस्कृत अकादमी एतदर्थं किमपि कार्यं करोति? स्वामी रामतीर्थ संस्कृत अकादमी एकं निर्धारणम् इत्युक्ते स्वामी रामतीर्थ संस्कृत अकादमी द्वारा एकं निर्धारणं कृतमस्ति। संस्कृतं पठित्वा जनानां यथा धारणा वर्तते, वयं तां धारणां बहिः निष्कासयामः। संस्कृतं पठित्वा केवलं पोंगा पंडित इति जनाः वदन्ति, केवलं सः एव न भवति। संस्कृतस्य यः मानवः अध्ययनं करोति, सः भारतीय प्रशासनिक सेवायाः अध्ययनं कर्तुं शक्नोति, IAS, IPS, राज्य प्रशासनिक सेवायाः अध्ययनं कर्तुं शक्नोति। जनानां यत् अवधारणा नास्ति, अद्य वर्तमान समये जनाः न जानन्ति, तेषां कृते अहम् एतद् वदन् अस्मि। सः अध्यापकः भवितुं शक्नोति, धर्मगुरु भवितुं शक्नोति, सम्पादकः, अनुसन्धान सहायकः, इतोपि अहं किं वदामि, सः आरक्षकः भवितुं शक्नोति। एवं कथं न? सैनिकः भवितुं शक्नोति। अस्माकं भारतीय सेनायाः तत्र एकं पदम् अस्ति, JCO, जूनियर कमीशन ऑफिसर इति कथ्यते, धर्मगुरु। तत्रापि संस्कृतस्य अध्ययनं कृत्वा सः तत्र स्वस्य अध्ययनमाध्यमेन, स्वप्रबलमाध्यमेन सः तत्र तत्पदं प्राप्तुं शक्नोति। उद्योगपति भवितुं शक्नोति, अनन्तरं भाषासलाहकार सः भवितुं शक्नोति। संस्कृतस्य अध्ययनं कृत्वा बहुविध स्थानानि सन्ति यत्र सः गन्तुं शक्नोति। व्यक्तित्वविकासः यदि अहं वदामि, संस्कृतं विहाय महोदयः व्यक्तित्वविकासः नास्ति। एवम् अहमपि तद्वद् अनुभवामि। सर्वे अपि विद्वांसः जानन्ति, जन्मकालतः मृत्युपर्यन्तं ये 16 संस्काराः सन्ति ते संस्कृतभाषायां निहिताः सन्ति। यदि वयं तेषां सर्वेषामपि यदि वयम् अध्ययनं कुर्मः, जानीमः, तो संस्कृतं विहाय मानवस्य व्यक्तित्वविकासः नैव शक्यते। उदाहरणरूपेण वदामि, यदि कश्चिदपि मानवः, सः निरक्षरः भवतु,
साक्षरः भवतु अथवा यत्र कुत्रापि सः निवासं करोति, यदि सः संस्कृतस्य अध्ययनं करोति, संस्कृतस्य अध्ययनं मास्तु, संस्कृतस्य यदि समीपे अपि यदि वासं करोति, सः आतङ्कवादी कदापि न भविष्यति। एवं सः निराचारः कदापि न भविष्यति। तस्य मुखे सुष्ठु भाषणं भविष्यति। एवं सः पारिवारिकः भविष्यति, सः संस्कारी भविष्यति। सः यत्र यत्र गमिष्यति तत्र तत्र तस्य मुखं दृष्ट्वा जनाः वदिष्यन्ति, पश्यतु संस्कृतजनः गच्छति, संस्कृतं पठित्वा एतादृशः जनः भवति। साधु। तर्हि अहम् एतदपि वक्तुं शक्नोमि यत् स्वामी रामतीर्थ संस्कृत अकादमी बहुविधानि कार्याणि करोति। सत्यम्। अपि च भवादृशा ये अकादम्याः सर्वे स्वयं सेवकाः इति वक्तुं शक्नोमि। शक्यते। ये सेवकाः, वयं तु सर्वे संस्कृत सेवकाः। ये संस्कृत सेवकाः ते बहुविध कार्याणि कुर्वन्ति। अपि च संस्कृतस्य के लाभाः संस्कृतस्य अध्ययनेन अत्र भवता विशदतया वर्णितम्। तर्हि अस्य कार्यक्रमस्य संस्कृत सौरभम् इति कार्यक्रमस्य कृते भवान् अत्र आगतवान्। अपि च स्वीयवाण्या यानि यानि कार्याणि क्रियन्ते तेषां के लाभाः इति वर्णितवान्। तदर्थं बहुविधा हार्दिका धन्यवादाः। अहम् अन्ते एकं लघुवाक्यं वक्तुम् इच्छामि। भारत भूषा संस्कृत भाषा विलसतु हृदये हृदये, संस्कृति रक्षा राष्ट्र समृद्धिः भवतु हि भारत देशे, भवतु हि भारत देशे। भारत भूषा संस्कृत भाषा विलसतु हृदये हृदये, संस्कृति रक्षा राष्ट्र समृद्धिः भवतु हि भारत देशे, भवतु हि भारत देशे। भारत भूषा संस्कृत भाषा विलसतु हृदये हृदये, संस्कृति रक्षा राष्ट्र समृद्धिः भवतु हि भारत देशे, भवतु हि भारत देशे। साधु साधु। इतः परं भवन्तः श्रोष्यन्ति संस्कृत अकादम्याः, दिल्ली संस्कृत अकादम्याः सचिव महोदयेन डॉक्टर जीतराम भट्ट महोदयेन अत्र उपस्थापितः आलेखः, यो हि गणतंत्र दिवस विषयकः अस्ति। गणतंत्र दिवसस्य किं महत्वम् इति भवन्तः जानन्ति, तर्हि श्रूयन्ताम् तदालेखम्। नमस्कारः। वयं जानीमः यत् राष्ट्रम् अस्माकं गणतन्त्रीयं वर्तते। अनेकेषां शताब्दीनाम् अनन्तरं सञ्जाते स्वतन्त्रे देशे अस्माकं 50-उत्तर-1900तमे वर्षे जनवरी मासस्य 26 दिनाङ्के गणतन्त्रस्य स्वकीयः मौलिकः संविधानः प्रारब्धः जातः। संविधान निर्मातृभिः भारतीय नागरिकाणां सामाजिक, राजनीतिक, आर्थिक, धार्मिक आवश्यकताभिः सह विचाराणाम् अभिव्यक्तेः स्वतन्त्रता, मानवतया सह राष्ट्रहित भावना च संविधाने निर्दिष्टः। सर्वेषां कृते भोजनं, वस्त्रम्, आवासश्च भवेयुः इति मानवमूल्यानां रक्षणेन सह धार्मिक्याः स्वतन्त्रतायाः अपि तत्र निर्देशोऽस्ति। गणतन्त्रं नाम जनता जनैः निर्वाचितानां शासन व्यवस्था अस्ति। भारते एतादृशी व्यवस्था वैदिककालतः एव आसीत्। कौटिल्यस्य अर्थशास्त्रं तु पंचायत व्यवस्थां पूर्वमेव निर्दिष्टवान्। यद्यपि आधुनिकः 17-1900तमे वर्षे रूस देशीय जनक्रान्तेः अनन्तरं जनतन्त्रस्य नवीनं स्वरूपं स्वीकुर्वन्ति, किन्तु भारते तु सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, वसुधैव कुटुम्बकं, संगच्छध्वं संवदध्वं, संवो मनांसि जानताम् इत्यादिभिः सूक्तिभिः ऋषिभिः गणतन्त्रस्य अवधारणा समुद्घुष्टा। यद्यपि यदा कदा भारतीय गणतन्त्रीय व्यवस्थायां प्रक्रियावशात् समष्टिगत मूल्येषु व्यष्टिगत मूल्यानि प्रभावितानि इव दृश्यन्ते, किन्तु कालक्रमेण अधिनायकवादस्य व्यष्टिवादस्य वा बाधनं स्वतः एव भवति। यतः
भारतीयलोके गणतन्त्रस्य संस्काराः पुरातनाः सन्ति। अस्माकं प्रकृतिः गणतन्त्रीया, अस्माकं गणतन्त्रम् अपि अस्माकं। वैदेशिकानां जीवनमूल्यानाम् अपेक्षया भारतीय जीवनमूल्यानां रक्षणेन एव भारतीय गणतन्त्रम् अधिकं समृद्धं भविष्यतीति मे विश्वासः। अहं जीतराम भट्टः भवद्भ्यः सर्वेभ्यः गणतन्त्रदिवसस्य शुभकामनाः वितनोमि। जयतु भारतं, जयतु संस्कृतं। नमस्कारः। अनेन सहैव कार्यक्रमोऽयं सम्पन्नतामेति। नमस्कारः।